व्याख्यां मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशवत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। पूर्वदिने तिस्य पुनर्वसोर्नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यम् इति सूत्रस्य व्याख्यानं जातमासीत्। अद्य स्वरूपाणाम् एकशेषेक विभक्तौ इति सूत्रस्य व्याख्यानं भवति। स्वरूपाणाम् एकशेषेक विभक्तौ इत्यत्र स्वरूप शब्दस्य का व्युत्पत्तिः पूर्वम् एतत् विचारणीयमस्ति। समानं रूपं येषां ते स्वरूपाः। अत्र समान शब्दस्य स्थाने ज्योतिर्जनपति इत्यादि सूत्रेण अत्र सभावः भवति, तेन स्वरूप इति शब्दः भवति। अत्र बहुव्रीहि समासः। स्वरूपाणां शब्दानाम् एक विभक्तौ यानि एक विभक्तौ परतः एक शेषो भवति एवं रूपेण सामान्यतया अर्थः आयाति। अत्र रूपेण सह वर्तते इति स्वरूपाः। एवं रूपेण अत्र अन्येन बहुव्रीहि समास विधायकेन सूत्रेण तत्र अत्र सूत्रं यद् वर्तते तेन सहेति तुल्ययोगे इत्यनेन न भवति। कथं न भवति? यतोहि तत्र व्यभिचाराभावात्। अत्र रूपशब्दः श्रोत्रग्राह्य शब्द संबन्धनि स्वरूपे वर्तते। शब्द विषये न तु तत्र चक्षुर्ग्राह्ये शुक्लादो इति तत्र, यतोहि एतत् शब्दानुशासन। तो शब्दानुशासने शब्दानामेव स्वरूपं गृह्यते न तु अन्येषां द्रव्यस्थगुणानाम् इति कृत्वा अत्र रूपेण सह वर्तते एव रूपेण विग्रहः न भवितुमर्हति, अपितु समानं रूपं येषाम् इति स्वरूपाः एवमेव एतस्य विग्रहः भवितुमर्हति। अत्र यत्र द्वयोः विवक्षितयोः अथवा बहुषु विवक्षितेषु तत्र एकः शिष्यते, इतरे निवर्तन्ते। यथा वृक्षश्च वृक्षति इति वृक्षौ, तत्र एक वृक्षः वृक्षशब्दः शिष्यते, एकश्च लुप्यते। यत्र वृक्षस्य वृक्षश्च इति वृक्षाः भवति वृक्षा भवति, तत्र एकः वृक्षः शब्दः शिष्यते,
इतरे निवर्तन्ते। अत्र यदा द्वितीयविवक्षायां द्वयोः प्राप्तिः बहुतविवक्षां बहूनां प्राप्तिः इत्यस्य किं तात्पर्यं? तत्र एवमस्ति, प्रत्यर्थं शब्दनिवेशः इति नियमः। अर्थात् यस्य अर्थस्य प्रत्यायनाय शब्दः प्रयुज्यते तस्य सर्वस्य तत्र प्रयोगः प्राप्नोति। यथा एकस्य रामस्य वृक्षस्य बोधनाय वा एकः रामशब्दः द्वयो बोधनाय द्वौ रामशब्दौ बहूनां बोधनाय बहवः रामशब्दाः भवेयुः। प्रत्यर्थं शब्दनिवेशात् इत्यस्य तात्पर्यम्। एकेन अनेकस्य विधानं स्यात्, एतदर्थम् एतत् सूत्रम्। तत्र अनेकार्थाभिधानं तत्र एक शब्देन कथं भवितुमर्हति? यतो हि अनेकार्थाभिधाने अनेकेषां शब्दानां प्रयोगस्य प्राप्तिः भवितुमर्हति। एकेन तत्र अनेकेषाम् अभिधानं स्यात्, तदर्थम् अत्र एतत् सूत्रं क्रियते एकशेष विधानाय। अत्र विषये तत्र भूयान् विचारः वर्तते। अत्र हरदत्तः एतस्य विषये कथयति, अत्र पञ्चपक्षाः सम्भवन्ति। तत्र समानपर्यायः एक शब्दः, यथा तेनैकदिक् इतिवत्। समानत्वं च तेषां भेदाधिष्ठानं। पृथक् सर्वेभ्यः समानायां विभक्तौ परतः एकः शिष्यते इति प्रथमः पक्षः। द्वितीये पक्षे तत्र द्वन्द्वे इति वर्तते। तत्र विरूपेषु तत्र द्वन्द्वः भवति। यत्र समानरूपाणि सन्ति, सरूपाः शब्दाः सन्ति, तत्र तस्मिन् विषये यत्र विरूपाः वर्तन्ते तत्र द्वन्द्वः भवति। तत्र द्वन्द्वम् एक शेषो न बाधते निमित्तत्वात्। स्वरूपाणां यदा द्वन्द्वः प्राप्नोति तत्र द्वन्द्वे कृते समासात् एकस्यां विभक्तौ परतः अत्र एकशेषः भवति इति द्वितीयः पक्षः। अत्र द्वितीयपक्षे अत्र एक शब्दः संख्यावाची भवति। अत्र ह्रस्वो नपुंसके इत्यस्मात् सूत्रात् तत्र प्रातिपदिकस्य इत्यस्य अनुवृत्तिर्भवति। एक विभक्तौ इति तत्र सारूप्यस्य उपलक्षकं भवति। एक विभक्तौ यानि स्वरूपाणि दृष्टानि तेषां प्रातिपदिकानाम् एव अनैमित्तिकः एकशेषः भवति इति तृतीयः पक्षः अत्र कृतः वर्तते। अत्र विभक्ति शब्दः तत्र चतुर्थः पक्षः कः एवं तत्र प्रतिपादयति हरदत्तः। विभक्ति शब्दः कारक शक्ति वचनः, कारकवाचकः वर्तते। तत्र विभक्ति शब्दः कारकवाचकः कथं भवितुमर्हति? तदा व्युत्पत्त्या उच्यते। विभज्यते अनया प्रातिपदिकार्थः इति विभक्तिः इति विभक्ति शब्दस्य तत्र व्युत्पत्तिर्भवति। अर्थात एक विभक्तो इत्यर्थस्य एकस्मिन् कारके विवक्षिते यानि स्वरूपाणि तेषाम् एक शेषः। अत्र कारकं च विवक्षितं स्वनिमित्तां विभक्तिं प्रसूते
इति पृथक विभक्त्यन्तानाम् एक शेषः इति चतुर्थः पक्षः स्वीकृतः वर्तते। एवमेव स्वरूप समुदायात् एकस्यां विभक्तौ परतः एक शेषः भवति इति पंचमः पक्षः। एतेषां पक्षाणां तत्र कः पक्षः ज्यायान् कस्मिन् पक्षे एतस्य सूत्रस्य प्रवृत्ति भवितुमर्हति एतस्मिन् विषयेपि हरदत्तः सम्यक्तया विचारयति। अत्र हरदत्तपक्षम् अतएव उपस्थापयामि यत् भाष्यस्य सारांशभूतः विचारः अत्र दत्तः वर्तते। यतो हि भाष्ये भूयान् विचारः एतस्मिन् सूत्रे वर्तते। अत्र कथम एवं भूताः पक्षाः अत्र आश्रिताः पंचपक्षाः तेषां विवरणं प्रदर्शितम्। अधुना कः पक्षः जायान् सर्वेपि पंचपक्षाः तत्र शोभनाः वर्तन्ते। आहुष्यत् तत्र कश्चन एकः पक्षः, द्वौ पक्षौ, त्रयः पक्षाः, चत्वारः पक्षाः वा एवं कश्चन विचारः भवति। तत्र प्रथमः पक्षः यः वर्तते समान पर्यायिक शब्दः तेन समानत्वं वेदाधिष्ठानम् अत्र सर्वे समानायां विभक्तौ परतः एकः शिष्यते। एतस्मिन् पक्षे वृक्षस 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 इति बहुतवीक्षायां स्थिते तत्र पूर्वयोः तत्र द्वयोः निवृत्तौ स स वृक्ष स इति स्थितिर्भवति। एतस्मिन् समये मध्य संबंधिना तत्र यः सुविभक्ति अत्र स स इति यत्र वर्तते तस्य हलङ्ग्याभ्यो दीर्घास्वतस्य प्रकृतं हल इति सूत्रेण तत्र द्वयोः लोपः भवति। तो सः हलङ्ग्या लोपे तदितरयोः श्रवण प्रसंगः एवं आद्यन्तयोरपि निवृत्तौ द्रष्टव्यः। तो परयोः द्वयोः निवृत्तौ अपि शिष्यमाण संबंधिनः विभक्तेः तत्र लोपस्य असिद्धिरेव भवति। एवं गोदौ वर्णाः इत्यादौ च पृथक द्विवचनयोः परतः एक शेषे तत्र तयोः श्रवण प्रसंगः स्यात्। अर्थात् तत्र विभक्तिद्वयस्य श्रवण प्रसंगः स्यात्। यत्र हि प्रत्यय निमित्तता प्रकृति निवृत्तिः तत्र केवलस्य प्रत्ययस्य प्रयोगो भवत्येव। यथा यान् एवं रूपेण अयं पक्षः विचारितः। एवमेव तत्र द्वितीये पक्षे अश्व अश्व औ इत्यवस्थायां विभक्त्यापेक्षात् शेषात् पूर्वम् अंतरंगत्वात् समासान्तोदात्ते कृते यदि पूर्वशेषः तर्हि सर्वानुदात्तं पदं स्यात्। परशेषे तु अश शब्दः अन्तोदात्तः स्यात्। एवं यथा रिच शब्दः वर्तते तो रिक्ष रिक्ष इति रिचौ अत्र अंतरंगत्वाद् ऋक्कु रघुपथामानक्षे इति सूत्रेण अत्र समासान्तः अत्र प्रत्ययः स्यात्। तेन कृते विभक्तेः अकारेण व्यवधानात् तत्र एक शेषः न स्यात्। यतो हि समासान्तो हि समास ग्रहणेन गृह्यमाणः तमेव न विदध्यात् स्वरूपं तु विदध्यात् एव। एक ग्रहणं चापि अत्र अनर्थकं भवति। नहि द्वन्द्वात् युगपत् अनेका विभक्तयः विभक्तिः संभवति एवं रूपेण विचारितं वर्तते। यदि पुनः एक विभक्तौ इत्येतत् अकृत्वा द्वन्द्वक्रियानन्तरमेव एक शेषः इति उच्यते। एवमपि पादौ पादाः इत्यादौ तो द्विवचन बहुवचने न स्याताम्। कथम तत्र पाद शब्द से प्राण्यंगत्वात् अत्र एकवत् स्यात् अर्थात् समाहारत द्वन्द्व एव स्यात्। पादम
इति स्यात् पादौ पादाः इति रूपं न स्यात् इति द्वितीये पक्षे तत्र विचारः भवति। तृतीये पक्षेपि कश्चन दोषः यथा तत्र मातृशब्दौ द्वौ भवतः एकः जननीवाची एकश्च तत्र माङ्माने इत्यस्मात् धातोः त्रिच् प्रत्यये कृते सति तर्हि प्रमातृवाची भवति अपरः मातृशब्दः। तत्र द्वयोः सर्वस्थान विषयकं स्वरूपं विहाय अन्यत्र सर्वत्र समान रूपत्वं भवति। यथा मात्रा मातृभ्यां मातृभिः, मात्रे मातृभ्यां मातृभ्यः, मातुः मातृभ्यां मातृभ्यः, मातुः मात्रोः मातृभ्यां, मातरि मात्रोः मातृषु, एषु सर्वासु विभक्तिषु तत्र समानरूपत्वं दृश्यते। सर्वस्थाने विभक्तौ परे एव तत्र वैरूप्यं दृश्यते। तत्र जननीवाची मातृशब्दस्य माता मातरौ मातरः इत्यादि रूपं भवति। प्रमातृवाचकस्य मातृशब्दस्य माता मातारौ मातरः इत्यादि रूपं भवति। अत्र क्वचित् विभक्तौ सारूप्यादपि सर्वत्र एकशेष प्रसंगः स्यात्। एवमेव यथा हरित शब्दः, हरित शब्दः यदा वर्णवाची भवति स्त्रीत्वविवक्षायां वर्णावदात् धातोः पुनः इति सूत्रेण अत्र नकारे सत्ये हरिणी शब्दः निष्पद्यते। एकस्य हरिणत्वजाति विशिष्टा स्त्री हरिणी भवति। अत्र एकः हरिणी शब्दः हरितत्वगुण विशिष्टा काचन स्त्री, एकश्च हरिणी शब्दः हरिणत्वजाति विशिष्टा स्त्री। एवं उभयत्र हरिणी शब्दः वर्तते। अत्र अनयोः एकशेषः न स्यात्। यद्यपि ज्ञन्तावस्थायां सारूप्येपि प्रातिपदिकावस्थायाम् अनयोः वैरूप्यं वर्तते इत्ययं विचारः अत्र भवति। चतुर्थः यः पक्षः, अत्र निवर्तमानः शब्दः यद्यपि विभक्त्या सह निवर्तते शिष्य, किन्तु शिष्यमाणस्य एकवचन प्रसंगः यः शिष्टः भवति सः द्वित्वस्य बहुत्वस्य बोधकः भवितुमर्हति। अतः अत्र पंचमं पक्षम् आदाय एव अत्र अयं सूत्रार्थः भवति। एक विभक्तौ यानि स्वरूपाणि एव दृष्टानि तेषाम् एक एव शिष्यते, अन्ये लुप्यन्ते एव रूपेण एतस्य विचारः सामान्य रूपेण अत्र कृतः वर्तते। यद्यपि अत्र हरदत्तेन भूयान् विचारः कृतः वर्तते, किन्तु तत्र भाष्य व्यतिरिक्तः प्रसंगः स्यात्। अस्माकम् उद्देश्यं भाष्य विचारः वर्तते कृत्वा भाष्य ग्रन्थे एव एतस्मिन् विषये विचार्यते। भाष्ये तावत् पूर्वं पदकृत्य विचारः वर्तते। स्वरूपाणाम् एकशेष विभक्तौ इत्यत्र रूप शब्दस्य किं तात्पर्यम्, एक ग्रहणस्य किं प्रयोजनं, शेष ग्रहणस्य किं प्रयोजनम्, एवमेव तत्र एक विभक्तौ इत्यस्य किं तात्पर्यम्, एवं तत्र प्रश्नाः उत्थापिताः, जिज्ञासाः उत्थापिताः, तासां जिज्ञासानां समाधानं विहितं भवति। पूर्वं प्रश्नः भवति रूपग्रहणं किमर्थम्। यथा पूर्वं विचारितम् अत्र रूप शब्दः अर्थात् शब्दस्वरूपवाची भवति, किन्तु रूपग्रहणं किमर्थम् इति विषये प्रश्नः कथम् अयम् उत्थापितः भगवता भाष्यकारेण
रूपग्रहणं किमर्थम् इति प्रश्नस्य विषये कः तर्कः तं तर्कम् उपस्थापयति तत्र कैयटः। रूपस्य अंतरंगत्वात् अहेयत्वात् उपदेशानपेक्षणाच्च तत्कृतमेव समानत्वं गृहीष्यते प्रतिपत्तिलाघवं च समानानाम् इत्युच्यमाने भवति। रूढशब्दत्वात् समानशब्दस्य तुल्यार्थत्वावगमात् स्वरूपाणाम् इति पुनरुच्यमाने पदद्वयावर्थावगमपूर्वक अन्यपदार्थावगमात् प्रतिपत्तिगौरवं भवति इति प्रश्नः। इति प्रश्नस्य आशयं प्रकटयति कैयटः। यतो हि शब्दस्य यत् स्वरूपं किं वर्तते तस्य शब्दस्य तादृशी आनुपूर्वी तदेव स्वरूपं तस्य तो तत् अन्तरंगं वर्तते। यतो हि आनुपूर्वीं विहाय तस्य शब्दस्य स्वरूपस्य तत्र प्रत्यक्षता न भवितुमर्हति। अतएव तत्र हेयं न भवति। यदा हेयं न भवति तदा तस्य उपदेशस्य पृथक्तया अपेक्षा न भवति। यतो हि तस्य अविनाभावरूपेण तत्स्वरूपं शब्दे तिष्ठत्येव। तो तत्कृतमेव समानत्वं गृहीष्यते। तादृशी या अनुपूर्वी वर्तते तत्शब्दस्य सा अनुपूर्वी तत्र गृहीता स्यात्। अतः रूपग्रहणस्य तत्र तथा आवश्यकता न प्रतीयते। प्रतिपत्तिलाघवं च समानानाम् इत्युच्यमाने भवति। समानानाम् एक शेषः एक विभक्तो इत्येव कृते सति तत्र किं भवति ज्ञानलाघवमपि भवति। प्रतिपत्तिलाघवं ज्ञानलाघवम् इत्यपि भवति। अपि च समानशब्दः कीदृशः रूढशब्दः। समानस्वरूपार्थे एव समानशब्दः रूढः तत्र रूढः भवति। तेन रूढशब्दः समानशब्दस्य तुल्यार्थता याः ज्ञानं स्वतः भवति। यदा स्वरूपाणाम् इत्युच्यते तदा पुनः उच्यमाने पदार्थाद्वयगमपूर्वक अन्य पदार्थस्य प्रतीतिः जायते। अतः एवं रूपग्रहणस्य कृते सति अत्र प्रतिपत्तिगौरवमपि भवति। फलतः रूपग्रहणं न करणीयम् इति मत्वा रूपग्रहणं किमर्थम् इति प्रश्नः इति कैयटः प्रतिपादयति। भाष्यकारः रूपग्रहणस्य प्रयोजन विषये प्रतिपादयति। समानानाम् एकशेषः एक विभक्तो इत्यत्युच्यमाने यत्रैव सर्वं समानं शब्दोर्थश्च तत्रैव स्यात्। वृक्षाः वृक्षाः इह न स्यात् अक्षाः पादाः माषाः। रूपग्रहणे पुनः क्रियमाणे तु न दोषः भवति। रूपनिमित्तत्वेन आश्रियते श्रुतौ च रूपग्रहणम्। अर्थात समानानाम् एकशेषः एक विभक्तो केवलम् एतदेव सूत्रं स्यात् तदा एतस् सूत्रस्य कुत्र प्रवृत्तिः भवति या भविष्यति। यत्रैव सर्वं समानम् अर्थात समानानुपूर्विकः समानार्थकः यः शब्दः तेषां यत्र द्वित्वविवक्षायां द्वयोः प्राप्तिः बहुत्वविवक्षां बहूनां प्राप्तिः तेषु एकः शिष्यते अन्ये लुप्यन्ते इति एतस्य स्वरूपं स्यात्। बहुतूनां तादृशं स्वरूपं का हानिः। तदा उच्यते यत्र एवं भूताः शब्दाः तेषां
अर्थोपि समानः आनुपूर्वी अपि समानः तत्र एक शेषः स्यात् यथा वृक्षाः वृक्षाः अन्येपि एवं भूताः शब्दाः किन्तु यत्र आनुपूर्वी तु समाना वर्तते किन्तु अर्थः भिन्नः भवति तत्र एक शब्दः न स्यात् यथा अक्ष शब्दः वर्तते अक्ष शब्दः तत्र देवनाक्षवाची गवाक्षवाची एवं रूपेण बहुषु अर्थेषु वर्तते तथैव पादशब्दोऽपि पादशब्दः चरणवाची अपि भवति अवयववाची अपि भवति तथा श्लोकपादः एवं रूपेण एतस्यापि भिन्नाः अर्थाः भवन्ति एवमेव माषशब्दः माषशब्दोऽपि तत्र अनेकार्थकः वर्तते तो तत्र अक्षपादमाश प्रभृतिषु शब्देषु समानानुपूर्विकेषु अर्थस्य भिन्नत्वात् एतेषु शब्देषु एकशेष प्रवृत्तिर्न भवितुमर्हेत् तेन माशौ माशाः पादौ पादाः अक्षौ अक्षाः इत्यादि रूपेण एतेषां तत्र व्युत्पादनं न भवितुमर्हेत् यदा रूपग्रहणं क्रियते तदा दोषो न भवति यतोहि रूपग्रहणेन केवलं तेषाम् आनुपूर्वी एव गृह्यते अर्थस्य अपेक्षा तत्र न भवति यदा एक विभक्तौ समानानुपूर्विकाः अनेके शब्दाः तत्र प्राप्नुवन्ति तेषाम् एकः एव शिष्यते अन्ये लुप्यन्ते इति स्वरूपं भवति तस्य ते भाष्यकारः कथयति रूपग्रहणे पुनः क्रियमाणे न दोषो भवति रूपं निमित्तत्वेन आश्रियते निमित्तत्वेन रूपस्य आश्रयणं भवति कथं निमित्तत्वेन रूपम् आश्रियते उच्यते श्रुतौ च रूपग्रहणं यतोहि शब्दस्य यत् श्रवणं भवति तत्र आनुपूर्व्याः एव श्रवणं भवति अर्थस्य श्रवणं न भवति अतः अत्र रूपनिमित्तत्वेन तत्र गृह्यते तत्र शब्दस्य विषये उक्तमपि श्रोत्रोपलब्धिः बुद्धिनिर्ग्राह्यः आकाशदेशः शब्दः एवं रूपेण शब्दस्य तत्र कथितं वर्तते अत्र अश्रूयते इति श्रुतिः श्रोतेन्द्रियग्राह्यम् अपि श्रुतित्वं वर्तते इति रीत्या अत्र श्रुतौ रूपस्य ग्रहणं वर्तते इत्थं रूपग्रहण विषये से तत्र प्रयोजनम् उपन्यस्तवान् भाष्यकारः अधुना पुनः अपरा जिज्ञासा भवति एक विभक्तौ इत्यत्र एक ग्रहणस्य किं फलम् अथ एक ग्रहणं किमर्थम् अत्र एक ग्रहण विषये प्रश्नः कथं जातः अत्र एक शेष इत्यत्र शेष शब्दः अत्र शिश अनुशिष्टौ धातोः भावे घञ् सति निष्पद्यते अत्र एतस्य व्युत्पत्तिं कथयति कैयटः शेषणम् इति शेषः भाव साधन पक्षे प्राथम्यात् एकस्यैव शेषः भविष्यति अनेषां शेषः न भविष्यति भाव साधन शिष्यते इति शेषः शिष्यते यः सः शेषः यदा अत्र कर्मणि घञ् प्रत्ययः क्रियते तथा कर्मणि घञ् पक्षे एकत्व संख्यायाः विवक्षितत्वात् एकः एव शिष्यते इति मत्वा अत्र प्रश्नः भवति अर्थात् अत्र शेष शब्दः
कर्मणि घय प्रत्ययान्तः अथवा भावे घय प्रत्ययान्तः इति मत्वा प्रश्नः अत्र वर्तते। एतस्य विषये तत्र नागेशः अपि किञ्चित् वक्ति। सः कथयति अत्र इतर्निवृत्तिविशिष्टम् अवस्थानं विधेयम्। इतर्निवृत्तिविशिष्टम् अवस्थानं विधेयम् तच्च एकस्य द्वयोः इत्याकाङ्क्षायां प्राथम्यात् एकस्यैव भविष्यति इत्यर्थः इति शेषणं शेषा इत्यस्य भावसाधनपक्षे व्याख्यानं कैयटस्य नागेशभट्टः विदधाति। एवं कर्मसाधनविषयेऽपि व्याख्यानं स्वकीयं विदधाति। तत्र हि स्वरूपाणां सम्बन्धी शिष्यते इत्यर्थः। तत्र आक्षिप्तसम्बन्धी पदे आक्षेपकसामानाधिकरण्याय एकवचनान्ते एकत्वविवक्षा। एवं रूपेण एतस्य कर्मसाधन इत्यस्य तात्पर्यं कथयति नागेशभट्टः। भाष्यकारः अत्र एकग्रहण विषये समाधानं प्रस्तौति। स्वरूपाणां शेषः एक विभक्तो इति यत्युच्यमाने द्विबहवोरपि शेषः प्रसज्येत एक ग्रहणे पुनः क्रियमाणे न दोषो। स्वरूपाणां शेषः एक विभक्तो यदा एक शेष इत्यत्र एक शब्दस्य प्रयोगो न भवेत् तदा स्वरूपाणां शेषः एक विभक्तो। यदा केवलम् इत्थमेव उच्यते तदा शेषः इत्यस्य एकस्य शेषो वा भवतु, द्वयोः वा शेषः भवतु, बहूनां वा शेषो भवतु, शेषस्तु शेषः। यथा चत्वारः प्रयोगाः प्राप्ताः भवन्ति तत्र चतुर्णां यथा त्रयाणां तत्र प्रयोगः प्राप्नोति तथैव चतुर्णां प्रयोगः प्राप्नुयात् तदा त्रयाणाम् एक तत्र शेषः स्यात्। एवं स्थितिः भवति। तदेव भाष्यकारः कथयति द्विबहवोरपि शेषः प्रसज्येत। बहूनां प्रसंगे तत्र एकस्यापि शेषः भवितुमर्हति, द्वयोरपि शेषः भवितुमर्हति। तत्र चतुर्णां पञ्चानां तत्र प्रसंगे तत्र बहूनाम् एक शेषः अर्थात् त्रयाणाम् एक शेषः तत्र प्रसज्येत। यदा एक ग्रहणं क्रियते तो एक ग्रहणे पुनः क्रियमाणे दोषः न भवति। तत्र एकः एव शिष्यते। द्वयोः प्रसंगे एकः, त्रयाणां प्रसंगे एकः, चतुर्णां पञ्चादीकानामपि प्रसंगे तत्र एकः एव शेषः भवति। एवम् अत्र विचारः भवति। अर्थात् अत्र शेष शब्दं भावघयन्तं मत्वा अत्र विचारः भवति। यत्र भावसाधनपक्षे व्याप्तिन्यायश्रणेन अनेकस्यापि शेषः भवितुमर्हति। कर्मसाधनपक्षे संस्कार्यत्वात् प्राधान्यसंख्यायाः अविवक्षा स्यात् यथा गृहं सम्मार्ष्ट इत्येवरूपेण। फलतः उभयप्रसंगे दोषसत्वात् अत्र तस्य दोषस्य परिहाराय अत्र एक शब्दः अत्र कथनीयः एव इति भाष्यस्य आशयः। एवं रीत्या एकशेष इत्यत्र एक शब्दस्य किं प्रयोजनं प्रयोगस्य वर्तते इति प्रतिपादितं भगवता भाष्यकारेण। अधुना शेषग्रहण विषये प्रश्नः भवति। स्वरूपाणाम् एकः एक विभक्तो इत्येव सूत्रं स्यात्। स्वरूपाणाम् एक शेषः एक विभक्तो इत्यत्र शेष पदस्य कथनस्य का आवश्यकता इति प्रश्नः। अथ शेषग्रहणं किमर्थम् इत्येवं रूपेण प्रश्नः भवति। तत्र अर्थः कथं स्यात् सूत्रस्य। यदा शेषग्रहणं न क्रियते स्वरूपाणाम् एकः विभक्तो इति रूपस्वरूपं स्यात् तर्हि अर्थः कः स्यात् सूत्रस्य। तदा उच्यते स्वरूपाणाम् अर्थात् एक विभक्तो यानि
स्वरूपाणि एव दृष्टानि तेषाम् एकः साधुः भवति एवं रूपेण क्रियते। एकः साधुः भवति। अत्र एवं सति अत्र वाक्यशेषः एतस्य अध्याहारः करणीयः स्यात्। एतस्य सम्यक् तात्पर्यं नागेशभट्टः प्रतिपादयति यत् शेषग्रहणे अक्रियमाणे कीदृशं स्वरूपं भवति, कस्य दोषः आपतति इति। षष्ठ्या विधेय बोधक शेषपदेन सामानाधिकरण्य योग्यः संबंधी आक्षेप्यते। तथा तत्र षष्ठ्या सत्वात् स्वरूपाणाम् इत्यत्र षष्ठी, तो षष्ठ्या विधेय बोधक शेषपदेन सामानाधिकरण्य योग्यः संबंधी शब्दः तत्र आक्षिप्तः भवति। स च एकवचनान्तः एव यद्यपि भवितुमर्हति तथापि तस्य विधेयेन शिष्यमाणत्वेन संस्क्रियमाणत्वेन अननुवाद्यत्वात् एकत्वविवक्षा इति तात्पर्य, अर्थात् एकत्वविवक्षाम् एकस्य शेषः भवति। स्वरूपाणां लक्ष्यानुसारतः व्याख्यानम् आश्रित्य अत्र निर्धारणे षष्ठी स्वीकर्तुं शक्यते। तत्र साध्वनुशासनाच्च किं करणीयम्, एकः किं भवति, तत्र साधु इत्यस्य अध्याहारः भवति। तेन तेषां मध्ये एकस्य साधुत्वे अपरस्य असाधुत्वेन तेषाम् अर्थानां तत्र निवृत्तिः भवति इति। एकः स्वरूपाणाम् एकः साधुर्भवति, अन्येषां एकः साधुर्भवति, एकस्य प्रयोगः साधुर्भवति इत्यर्थः। अन्येषां तत्र प्रयोगः, बहूनां प्रयोगः असाधुर्भवति इति सूत्रार्थस्य। तथा अपरोपि तत्र दोषः का भवति, भवतान् अनेन तु समेषामपि तत्र प्रयोगाणां सिद्धिः भवितुम् अर्हति। यथा रामस्य औ इत्यवस्थायाम् एकः रामः साधु भवति, अन्यः रामशब्दः तत्र निवर्तते, फलतः रामौ इति भवति, रामाः इति भवति। कः दोषः? भाष्यकारः कथयति तत्र दोषः भवति। स्वरूपाणाम् एक विभक्तो इति यत्युच्यमाने आदेशोऽयं विज्ञायते। अर्थात् स्वरूपाणां स्थाने एकः आदेशः भवति। एकः समानरूपकः तत्र उपस्थितत्वात् स्वरूपाणाम् इत्यस्थाने कः आदेशः स्यात्, तर्हि तत्र स्वरूपः एव कश्चन एकः एकादेशः भवति। वृक्ष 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 औ इत्यत्र वृक्ष वृक्ष औ इत्यत्र एकवृक्ष शब्दः एव तत्र द्वयोः स्थाने भवति इत्येवं रूपेण स्थितिर्भवेत्। तत्रापि इत्थं स्वीकारः भवितुमर्हति यत्र भवतूनाम् आदेशः का हानिः, तत्र द्वयोः स्थाने एकः आदेशः भवतु, बहूनां स्थाने एकः आदेशः भवतु, का हानिः? तो उच्यते तत्र को दोषः, यतोहि तत्र यः आदेशः तत्र अन्तरतमत्वं च तत्र सामान्यपूर्विकत्वरूपेण तत्र स्वरूपं स्यात्, तेन समानानुपूर्विक कश्चन एकः आदेशः स्यादेव, तर्हि का हानिः? तत्र अन्तरतमत्वं केन रूपेण ग्राह्यम् इति विषये यद्यपि प्रदीपकारेण तत्र सादृशतावच्छेदधर्मस्य विषये न किञ्चित् उक्तम्, किन्तु नागेशभट्टः कथयति शब्दतः अर्थतश्च। शब्दतः अपि सादृश्यं ग्राह्यं भवति, अन्तरतमत्वं सदृशतमत्वं ग्राह्यं भवति, अर्थतश्चापि सादृश्यतमत्वम्। अत्र सादृशतावच्छेदकधर्मः समानार्थत्वं समानानुपूर्विकत्वम् उभयोरपि ग्रहणं स्यात्। अत्र यदा तत्र को दोषः इति विषये
प्रश्नः भवति तत्र दोषं प्रदर्शयति भाष्यकारः। अश्वश्च अश्वश्च अश्वौ, अत्र द्वितीयविवक्षायाम् अश्वस्य अश्वस्य इति विग्रहे एकशेषे सति अश्वौ इति भवति। अत्र द्वयोः स्थाने एकः अश्वशब्दः भवति। अत्र दोषः कः भवति? आन्तर्यतः द्युदात्तवतस्थानिनः द्युदात्तवान् आदेशः प्रसज्यते। अत्र अशु धातोः तत्र श्वन प्रत्यय कृते तत्र वन प्रत्यय कृते सति अत्र अश्व शब्दः निष्पद्यते। नित्यादि नित्यम् इति सूत्रेण अश्व शब्दः आद्युदात्तः भवति। तर्हि द्वौ अपि अश्व शब्दौ वर्तेते, उभौ अपि अश्व शब्दौ आद्युदात्तौ भवतः। आन्तर्यतः उभयोः स्थाने यः अश्व शब्दः स्यात् आदेश रूपेण सः द्युदात्तवान् स्यात्। तत्र अकारोऽपि उदात्तः स्यात्, अश्व इत्यत्र वकार घटकः अकारोऽपि उदात्तः स्यात्। अयं दोषः। अपरोऽपि दोषः अत्र दत्तः, लोप्य लोपिता च न प्रसज्येत। लोप्य लोपिता, लोप्य लोपिता इत्यस्य किं तात्पर्यम्? तत्र कस्य लोपः स्यात् कस्य वा न स्यात्। तो लोपनीयस्य लोपित्वं लोपसम्बन्धः अपि न भवितुमर्हति। कस्य एतस्य लोपो वा स्यात् तस्य वा लोपो स्यात्, एतस्य निर्धारणं न भवितुमर्हति। तत्र दोषः कः स्यात्? तत्र को दोषः? एतस्मिन् विषये भाष्यकारः कथयति, गर्गाः वत्साः विदा उर्वाः। अत्र यदा अत्र गर्ग शब्दः, गर्गस्य गोत्रापत्यं गार्ग्यः भवति, बहुवचने गर्गाः भवति। एवमेव अत्र वात्स्यः इत्यत्र, एवं वैद्यः इत्यत्र, एतेषु बहुवचनेषु तत्र यय प्रत्ययस्य गार्ग्य वत्स इत्यत्र, अय प्रत्ययस्य विदा अत्र उर्वा इत्यत्र च ययोश् इत्यनेन तत्र ययोश् इति सूत्रेण यः लोपः भवति भौतविवक्षायां, तत्र अत्र ययो बहुषु अयोभ्यः तत्र अयो बहुषु इत्युच्यमाने अत्र लुङ् न प्राप्नोति, तत्र लुङ् न स्यात्। यतोहि प्रकृतिः अर्थभेदात् एकैव वर्तते। यः प्रत्ययाः तु बहवः सन्ति। तो यः अकृतेः एकत्वात् व्यवधानाभावात् अनेकस्य प्रत्ययस्य परत्वं न विरुध्यते। तत्र यथा गर्ग य य य इति स्थितिः स्यात्। यदा गर्ग शब्दं मुक्त्वा प्रत्ययानाम् एव एकः यः शब्दः आदेशः क्रियते, तदा तस्य बहुवर्थत्वात् तत्र लुक् प्रसंगः स्यात्। और यदा तु विरूपाणाम् अपि समानार्थानाम् एकशेषवत् आदेशः क्रियते, तदा सप्रकृतिकः क्रियते। तत्र गर्ग या इत्यस्य अन्ययोश्च य शब्दयोः गर्ग य शब्द इति आदेशस्य प्रसंगः स्यात्। तत्र य शब्दान्तस्य बहुषु वृत्तिः स्यात्, न तु प्रत्ययमात्रस्य। एवं रूपेण अत्र दोषः भवति। सः दोषः न स्यात्, न वा भवेत्। एतदर्थम् अत्र शेषग्रहणं क्रियते इति भाष्यकारः प्रतिपादयति।
यद्यपि यत्रापि कश्चन तर्कः भवति मा भूत एवं ययन्तं यद् बहुषु अयन्तं यद् बहुषु इत्येवं भवति। अर्थात यह ययन्त अर्थात यय प्रत्ययान्त शब्दः बहुत्व विवक्षायां वर्तते, यत्र अयन्त प्रत्यय अयन्त शब्दः बहुत्व विवक्षायां वर्तते तेषां तत्र एकशेषः आदेश पक्षेपि वचन सामर्थ्यात् सारूप्यत्यात् यय बुद्ध्युत यय तत्र बुद्ध्या तत्र ग्रहणं कृत्वा अत्र यय बुद्ध्या अयन्त इत्यादीनां तत्र आदेशः तादृशः भवितुम् अर्हति। तेन रीत्या तथा समाधानं कर्तुं शक्यते। अर्थात तत्र आदेश पक्षेपि वचन सामर्थ्यात् यतो हि वचनं वर्तते तो सारूप्यात् तत्र ययन्तानां मध्ये तत्र यन्तस्यैव एकशेषः अयन्तानां मध्ये यन्तस्यैव एकशेषः। फलतः तत्र यथा गार्ग्यः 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 एवं वैदः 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 एव रूपेण तत्र बहुषु प्राप्तेषु एकः एव आदेशः भवति गार्ग्य तत्रापि यः प्रत्ययस्य वैदः इत्यत्र अ प्रत्ययस्य लोपे सति गर्गाः वात्साः वैदाः एव रूपेण तत्र प्रयोगः भवितुम् अर्हति। न कश्चन दोषः इति चेत् प्रतिपाद्यते तदापि नैवं शक्यं यह दोषः स्यात्। तत्र कः दोषः? काश्यप प्रकृतकयः काश्यपः इति काश्यप इव अयं तत्प्रकृतिः इति तत्र विषये तत्र काश्यप प्रतिकृतयः काश्यपः एव भवन्ति। तो काश्यपस्य इत्यत्र प्रतिकृति प्रचय विवक्षायाम् एकः काश्यपः प्रयुज्यते, अन्येषां तत्र प्रयोगः न स्यात् इति कृत्वा अत्र शेषशब्दस्यापि कथनम् आवश्यकं भवति इति सम्यक्तया अत्र प्रतिपादितवान् भाष्यकारः। पुनः प्रश्नः भवति अत्र एक विभक्तौ इति किमर्थम्? सूत्रे एक विभक्तो इत्यस्य का आवश्यकता वर्तते? एक विभक्तो यानि स्वरूपाणि एव दृष्टानि इत्यर्थ तत्र ज्ञानाय अत्र एक विभक्तो यत् क्रियते तत्र वास्तविकं प्रयोजनं किमस्ति इति विचारः भवति। अत्रोच्यते पयः पयो जरयति वासो वासच्छादयति ब्राह्मणाभ्यां च कृतं ब्राह्मणाभ्यां च देहि। अत्र दोषः स्यात्। अत्र एक विभक्तो यदा न क्रियते तदा स्वरूपाणाम् एकशेषः इति सूत्रं स्यात्। तो स्वरूपाणाम् एकशेषः अर्थात यत्र कुत्रापि वाक्ये स्वरूपाणां प्रयोगः भवति तत्र एकशेषः भवति। यथा पयः पयो जरयति, वासः वासः छादयति, ब्राह्मणाभ्यां च देहि, ब्राह्मणाभ्यां च कृतम्। अत्र पयः पयः इत्यत्र स्वरूपाणां प्रयोगः, वासः वासः इति स्वरूपाणां प्रयोगः, ब्राह्मणाभ्यां ब्राह्मणाभ्यां च इति स्वरूपाणां प्रयोगः। तेषां तत्र एकशेषः स्यात्। तत्र एकशेषः न भवेत् एतदर्थम् एक विभक्तो इति कथनं वर्तते। एवं सम्पूर्णस्य सूत्रस्य तत्र तद्घटकपदानां तत्र यत् पदकृत्यं तेषां प्रयोजनं भगवता भाष्यकारेण प्रतिपादितम्। अधुना सूत्र प्रयोजन विषये प्रश्नः भवति किमर्थमिदं सूत्रम्? एतत् सूत्रस्य का आवश्यकता इति प्रश्नः। भाष्यकारः तथैव प्रश्नं विदधाति किमर्थं पुनरिदमुच्यते? एतस्य सूत्रस्य का आवश्यकता इति। अत्र अयं प्रश्नः कथं जातः?
यतो हि पंचकम प्रातिपदिकार्थः इति पक्षे जाति प्रातिपदिकार्थः, व्यक्ति प्रातिपदिकार्थः, लिंगम प्रातिपदिकार्थः, संख्या प्रातिपदिकार्थः, कारकम प्रातिपदिकार्थः। यदा द्विकम प्रातिपदिकार्थः इति पक्षः जाति पदार्थः, व्यक्ति पदार्थः। तो जाति इत्यत्र केवलं तत्र यदा जाति दृष्ट्या प्रयोगः क्रियते तदा एकः एव प्रयोगः स्यात्। यदा तत्र भवति विचारः भवति तादृशः, यथा ब्राह्मणं न हन्यात् इति एकः प्रयोगः भाष्ये आगतः। अत्र चेत् व्यक्तिः विवक्षितं स्यात् तर्हि कमपि एकं ब्राह्मणं विहाय अन्य सर्वेषां चेत् वधः क्रियेत तर्हि दोषः न स्यात्। तर्हि अत्र तत्र जातिः विवक्षते, अर्थात् ब्राह्मणत्व जाति विशिष्टान् जनान् न हन्यात् इत्यर्थः तत्र तात्पर्यम् आगच्छति। एवं तत्र व्यक्तेरपि प्रयोगः भवति, यदि तत्र व्यवहारः जातौ न कर्तुं शक्यते, फलतः तत्र जात्याश्रयाणां व्यक्तीनाम् आक्षेपः भवति कार्यविधाने। किन्तु यदा जातिशब्दार्थः इति मन्यते, जातेश्च एकत्वात् अनेक शब्द प्रयोगस्य आवश्यकता एव भवति, तेन आश्रयगत संख्यायाः द्वित्वस्य बहुत्वस्य वा तत्र शब्दे आरोप्य तत्र एकवचनस्य बहुवचनस्य प्रयोगः भवितुमर्हति जातिपक्षेपि। फलतः अत्र एतस्य सूत्रस्य जातिपक्षे आवश्यकता नास्ति इति मत्वा किमर्थं पुनरिदम् उच्यते इति प्रश्नः भवति। एतस्य समाधानं कात्यायनः भाष्यकारश्च प्रस्तुतः। प्रत्यर्थं शब्दनिवेशात् न एकेन अनेकस्य अभिधानम्। एतस्मिन् विषये पूर्वमपि उक्तमासीत्। प्रत्यर्थं शब्दाः अनिविशन्ते, अर्थात् एकस्य अर्थस्य बोधनाय एकः शब्दः, द्वयोः बोधनाय द्वौ शब्दौ, बहूनां बोधनाय बहवः शब्दाः प्रयुक्ताः भवन्ति। यतो हि एकः शब्दः एकस्यैव अर्थस्य बोधकः भवितुमर्हति, न बहूनां द्वयोर्वा। फलतः तत्र शब्दानाम् आवश्यकता भवति प्रयोगाय तत्तदर्थ परिज्ञानाय। अतएव भाष्यकारः कथयति प्रत्यर्थं शब्दाः अनिविश्यन्ते। प्रश्नः भवति प्रत्यर्थम् इति शब्दस्य किं तात्पर्यं, किमिदं प्रत्यर्थम् इति उच्यते। अर्थम् अर्थं प्रति प्रत्यर्थम्, दीर्घार्थे अव्ययीभावः, अर्थात् प्रत्येकम् अर्थं प्रति तेषां व्यवहाराय तत्र शब्दप्रयोगः भवति। प्रत्यर्थं शब्दनिवेशात्, अर्थात् प्रत्येकम् अर्थस्य ग्रहणाय तत्र तेषां शब्दानां प्रयोगः प्राप्नोति। एतस्मात् कारणात् न एकेन शब्देन अनेकस्य अर्थस्य अभिधानं प्राप्नोति, अर्थात् एकेन शब्द प्रयोगेण अनेकस्य अर्थस्य कथनं न भवितुमर्हति। तस्य अर्थस्य कृते भिन्नस्य शब्दस्य प्रयोगस्य सम्प्राप्तिर्भवति। तर्हि पुनः प्रश्नः भवति, भवतु नाम तादृशः प्रयोगः भवत्येव। यदा कश्चन
तत्र एकं फलं खादति, द्वे फले खादति, बहूनि फलानि खादति, तत्र एकैकं पृथक्तया आदैव तस्य भक्षणं विदधाति। एवं न भवति सर्वेषां भक्षणं युगपदेव करोति। तथैव तत्र शब्दप्रयोगविषयेऽपि वर्तते। एकस्य एकस्य अर्थस्य अभिधानाय तस्य तस्य शब्दस्य प्रयोगः अत्र भवति। का हानिः इति मत्वा प्रश्नः भवति, तत्र को दोषः भवतु नाम उच्यते। तत्र अनेकार्थाभिधानेन एकशब्दत्वम्। तत्र अनेकार्थाभिधाने अनेक शब्दत्वं प्राप्नोति। अर्थात अनेकार्थाभिधानार्थं तत्र अनेकेषां शब्दानां प्रयोगः करणीयः भवति। आवश्यकं किम् अस्ति? लाघवेन परिज्ञानाय कश्चन उपाय विशेषः परिकल्पनीयः भवति। यतोहि लाघवप्रियाः वैयाकरणाः एव न केवलं लाघवप्रियाः सर्वे जनाः भवन्ति। तत्र यत्र गौरवं विना कार्यं न भवितुमर्हति तत्रैव कार्यविषये गौरवं सर्वे सहन्ते। यत्र च लाघवेन कार्यं साधयितुं भवति तत्र लाघवेनैव सर्वं कार्यं साध्यते। तदेव भाष्यकारः प्रतिपादयति, इष्यते च एकेनापि अनेकस्य विधानं स्यात् तच्च अंतरेण यत्नं न सिद्ध्यति तस्मात् एकशेषः एवमर्थमिदम् उच्यते। इष्यते किम्? एकेनैव शब्दप्रयोगेण अनेकस्य अर्थस्य अभिधानं भवितुमर्हेत्। तच्च अभिधानं कथं भवितुमर्हेत्? यतोहि भवान् एव कथति प्रत्यर्थं शब्दाः विनिविशन्ते इति। तच्च केनापि यत्नेन भवितुमर्हति। यत्नं विना न भवितुमर्हति। तच्च अंतरेण यत्नं न सिद्ध्यति। कश्च यत्नः एवं भूतः एतत्सूत्र प्रयोगरूपः यत्नः। अतएव भाष्यकारः कथयति तस्मात् एकशेषः अतएव एकशेषस्य यः शिष्यते स लुप्यमानार्थाभिधायी। यदा रामश्च औ इत्यवस्थायां तत्र एकः रामः शिष्यते स रामशिष्य तत्र शिष्टः या रामशब्दः लुप्तस्यापि अर्थाभिधायी तथा स्वस्य लुप्तस्य च इति द्वयोः अर्थयोः अभिधायकः रामशब्दः अत्र भवति। एवं रामश्च जस् इत्यादि तत्र इत्यत्र बहुविवक्षाः एकः शिष्टः यः रामशब्दः सः तत्र लुप्तयोः द्वयोः स्वस्य च अर्थं विधाति इति बहूनां तत्र अर्थबोधः भवति रामः इत्यनेन। तो तस्मात् एकशेषः अतएव तत्र एकेन तत्र शब्देन अनेकस्य विधानं भवेत्। एतदर्थम् अत्र एकशेषः उच्यते, एकशेषः स्वीक्रियते। एवं रूपेण एतस्य विचारः अधुना यावत् जातः। अग्रे पुनः एतस्मिन् विषये विचारः भविष्यति। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।